एतगन्धपुष्पं सर्व देव देवीभ्यो नमः। ओम काली करलवदना विनिष्कान्ता शिवासिनी विचित्र खट्टाङ्गधरानमाला विभूषणा दीप जन्म परिधाना शुष्क मांसाति भैरवा अति विस्तार वदना जिह्वालन भीषणा। ओम वांगे तस्मै वक्कन्नै विद्याय नमः। वांगे तस्मै वक्कन्नै विद्याय नमः। एतात् अधिपतये विष्णवे नारायणाय नमः। ओम सम्प्रदानाय सपरिवार सवाहन सहित ओम ह्रीं श्रीं चामुण्डायै नमः। ओम वांगे तस्मै शर्करा नैवेद्याय नमः। ओम वांगे तस्मै शर्करा नैवेद्याय नमः। एतत् अधिपतये विष्णवे नारायणाय नमः। सम्प्रदानाय ओम ह्रीं श्रीं चामुण्डायै नमः। ओम वांगे तस्मै मिष्टान्न नैवेद्याय नमः। ओम वांगे तस्मै मिष्टान्न नैवेद्याय नमः। एतत् अधिपतये विष्णवे नारायणाय नमः। सम्प्रदानाय ओम ह्रीं श्रीं चामुण्डायै नमः। ओम वांगे तस्मै पानीय जलाय नमः। ओम वांगे तस्मै पानीय जलाय नमः। एतत् अधिपतये विष्णवे नारायणाय नमः। सम्प्रदानाय ओम नमो ह्रीं श्रीं चामुण्डायै नमः। ओम वांगे तस्मै वसनाय नमः। ओम वांगे तस्मै वसनाय नमः। ओम वांगे तस्मै वसनाय नमः। एतदधिपतये विष्णवे नारायणाय नमः। अधिपतये बृहस्पतये नमः। सम्प्रदानाय एतदधिपतये विष्णवे नारायणाय नमः। ओम सम्प्रदानाय ओम ह्रीं श्रीं चामुण्डायै नमः। ओम वांगे तस्मै आभरणाय नमः। ओम वांगे तस्मै आभरणाय नमः। ओम वांगे तस्मै आभरणाय नमः। एतदधिपतये विष्णवे नारायणाय नमः। सम्प्रदानाय।